श्रीगुरुभ्यो नमः। शिवेस्मिन् सन्दर्भे मया वक्तुम् इष्टः अंशः वर्तते घटविज्ञानं नान्तरीयकम् इति। घटविज्ञानं स्वयमेव प्रकाशते इति अस्य अर्थः वर्तते। अयञ्च विषयः माण्डूक्योपनिषदि 4थे श्लोके आयाति। तत्रत्यम् एव हि वेदान्तसिद्धान्तविषयम् इदानीं लघुरूपेण अहं प्रस्तोतुकामः अस्मि। तत्र घटज्ञानं कथं भवति इति प्रश्ने कृते वेदान्तिनाम् अयं सिद्धान्तः अस्ति यत् उपाधेययोः एकदेशस्थत्वे उपधेय अभेदप्रयोजकत्वम् इति नियमानुरोधेन अन्तःकरणं यद्वर्तते तदेव हि अन्तःकरणं चक्षुरादीन् द्वारीकृत्य घटविषयदेशं गच्छति। ततः घटाकारेण परिणमते। तदानीं घटावच्छिन्नं यच्चैतन्यम् अन्तःकरणवृत्त्यवच्छिन्नं च यच्चैतन्यं तदुभयं चैतन्यम् एकदेशे एव भवति इति धिया घटस्य ज्ञानं भवति इति। एवं तत्र एव एकः विशेषांशः अवगमनीयः अस्ति, अवगन्तव्यः वर्तते। तत्र प्रमाणव्यापारः कियत्पर्यन्तं भवति इति। प्रमाणव्यापारः अत्र अन्तःकरणं चक्षुरादीन् द्वारीकृत्य घटदेशं गच्छति। तत्र घट आवारकं यदज्ञानं तद् निवारयति। ततः घटज्ञानं स्वयमेव प्रकाशते इति अयम् एकः सिद्धान्तः वेदान्तिनां वर्तते। तर्हि घटज्ञानपर्यन्तं प्रमाणव्यापारः भवति वा इति चेत् न। तर्हि कियत्पर्यन्तं प्रमाणव्यापारस्य स्थितिः इति चेत् घट आवारकं यदज्ञानं वर्तते तस्य निवृत्तिपर्यन्तं केवलं प्रमाणव्यापारस्य स्थितिः। तदनन्तरं तु अज्ञाननिवृत्तेः उत्तरं तु घटज्ञानं स्वयमेव प्रकाशते इति। तर्हि किं जातं? घटज्ञानं स्वयमेव प्रकाशते इति इममेव अर्थं तत्र घटज्ञानं घटविज्ञानं नान्तरीयकम् इति शीर्षिकया मया इह उपपादितं वर्तते। तर्हि अधुना वयं वेदान्ते न्याये च तत्र प्रमाणव्यापारस्य विषये कथं भेदः वर्तते इत्येतत् वयं पश्यामः। वेदान्ते घटविज्ञानं स्वयमेव भवति इति वयं वदामः। तथा तत्र प्रमाणव्यापारस्य अज्ञाननिवृत्तिपर्यन्तमेव स्थितिः। ततः उत्तरं तु प्रमाणव्यापारः न हि भवति इति वेदान्तिनां सिद्धान्तः। न्याये तु घटविज्ञानपर्यन्तम् अपि प्रमाणव्यापारः भवति इति वदन्ति। नैयायिकाः वदन्ति एतेषां मते अन्तःकरणस्य घटदेशगमनं न हि विद्यते, किञ्च तत्र घटस्य अज्ञानावरणम् इत्यादिकम् अपि न वर्तते इति। एवं न्यायवेदान्तिनोः मध्ये प्रमाणव्यापारभेदः अस्ति। तर्हि अनेन अस्माभिः किं किं ज्ञातुं शक्यते इत्युक्ते अस्माकं मते यत् ज्ञानं नित्यं नित्यम् इति वदामः तर्हि इदानीं यत् ज्ञानं वर्तते तद् नित्यमेव इति अस्माभिः शक्यमेव उपपादयितुं, यतोहि प्रमाणव्यापारेण इह ज्ञानं न उत्पादितं वर्तते। तस्मात् कारणात् एवञ्च घटविज्ञानं नान्तरीयकम् इति। एवमेव दार्ष्टान्तिके अर्थात् ब्रह्मज्ञानविषये अपि अन्वयः कर्तव्यः वर्तते। तच्च अग्रिम वीडियो मध्ये वयं द्रष्टुं शक्नुमः। धन्यवादाः।